अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। अनादिनिधनं ब्रह्म शब्दतत्त्वं यदक्षरं विवर्तते अर्थभावेन प्रक्रिया जगतो यतः। इदानीं अन्तिमवर्गे अस्माकं 370तमकारिका जाता इति मन्ये, सत्यं वा? 370 पदेन वर्णा विद्यन्ते, तज्जातं। वर्णेषु अवयवान च वाक्यात्पदानाम् अत्यन्तं प्रविवेको न कश्चन, एतावत्पर्यन्तम् अभवत् इति मन्ये। तर्हि तत्र वैयाकरणानां मतम् उपस्थापयति। उक्तवान् एकनिमेषः, पेज् नम्बर् 83। तत्र पदभेदेऽपि वर्णानाम् एकत्वं न निवर्तते, वाक्येषु पदमेकं च भिन्नेष्वप्युपलभ्यते इति। न वर्णव्यतिरेकेण पदमन्यच्च विद्यते, वाक्यं वर्णपदाभ्यां च व्यतिरिक्तं न किञ्चन इति एतावत्पर्यन्तं मीमांसकानां मतम् उपवर्ण्य तदनन्तरं पुनः 370 470 इति कारिकाद्वयं वैयाकरणानां मतानुसारं वाक्यं वाक्यस्य एकत्वं तस्मिन् विषये प्रतिपादितं। तत्र 370तमः श्लोकः, पदेन वर्णा विद्यन्ते वर्णेषु अवयवान च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन इति तत्र श्लोकः आगतः। पदेन वर्णा विद्यन्ते वर्णेषु अवयवान च वाक्यात् पदानाम् अत्यन्तं प्रविवेको न कश्चन, एषा कारिका तु अस्माभिः स्वीकृता। तदनन्तरं पुनः अग्रिमा कारिका अस्ति, तस्य विषयः अस्ति एतमेव विषयम् अग्रे नयति, वाक्यस्फोटविषयकं तत्र अस्ति। शब्दः एकः अस्ति अथवा अनेकः अस्ति वा इति दर्शनभेदानुसारं तत्र मतभेदाः भवन्ति इति। अर्थात् शब्दः एकः अस्ति इति, अनन्तरं शब्दः अनेकमस्ति इति दर्शनभेदानुसारं तत्र मतभेदाः अपि प्रवर्तन्ते इति वक्तुं 74 470तम कारिका इदानीम् आरभते। द्वे अपि एकत्व नानात्वदर्शने अधिकृत्य शास्त्रे व्यवहारः, शास्त्रे उभयदापि व्यवहारः अस्ति। अर्थात् द्वे अपि एकत्वं शब्दैकत्वविषयेपि व्यवहारः प्रवृत्तः अस्ति, शब्दनानात्वेपि भिन्नं भिन्नं दर्शनम् आश्रित्य शब्द एकत्वविषयेपि शास्त्रं प्रवृत्तं, शब्दनानात्वविषयेपि शास्त्रं प्रवृत्तम् इति कथयितुम् एषा कारिका। तदेव तत्र अवतारिका, द्वे अपि एकत्वनानात्वदर्शने अधिकृत्य, अर्थात् शब्दैकत्वदर्शनं शब्दनानात्वदर्शनम् इति द्वे अपि एकत्वनानात्वदर्शने द्वे अधिकृत्य शास्त्रे व्यवहारः इत्याह, शास्त्रे तथा व्यवहारः प्रवर्तते इति तत्र आरम्भः। वयं पठामः। भिन्नं दर्शनमाश्रित्य, भिन्नं दर्शनमाश्रित्य व्यवहारोऽनुगम्यते, व्यवहारो अनुगम्यते। तत्र यन्मुख्यमेकेषां, तत्र यन्मुख्यमेकेषां तत्रान्येषां विपर्ययः, तत्रान्येषां विपर्ययः। भिन्नं दर्शनमाश्रित्य, भिन्नं दर्शनमाश्रित्य व्यवहारोऽनुगम्यते। व्यवहारोऽनुगम्यते। तत्र यन्मुख्यमेकेषां तत्रान्येषां विपर्ययः। एवं तत्र पदच्छेदः एवमस्ति। भिन्नं दर्शनम् आश्रित्य, भिन्नं दर्शनम् आश्रित्य व्यवहारः अनुगम्यते, व्यवहारः अनुगम्यते इति अस्ति। भिन्नं दर्शनम् आश्रित्य व्यवहारः अनुगम्यते। तत्र यत् मुख्यम् एकेषां, तत्र यत् मुख्यम् एकेषां तत्र अन्येषां विपर्ययः इति अस्ति। तत्र अन्येषां विपर्ययः। भिन्नं दर्शनम् आश्रित्य, भिन्नं दर्शनम् आश्रित्य व्यवहारः अनुगम्यते। तत्र कथं भवति? तत्र यन्मुख्यं, तत्र यद् मुख्यम् एकेषां तत्र अन्येषां विपर्ययः, मतभेदः अस्ति इत्यर्थः। तत्र पश्यतु, भिन्नं दर्शनम् आश्रित्य इति अन्वयः। भिन्नं दर्शनम् आश्रित्य अर्थात् भिन्नं दर्शनम् आश्रित्य इत्युक्ते शब्दानाम् एकत्वम् इति दर्शनं, शब्दानां नानात्वम् इति दर्शनं। तर्हि शब्द एकत्वं, शब्द नानात्वम् उभयदापि व्यवहारः अनुगम्यते। भिन्नं दर्शनमिति शब्दानाम् एकत्वम् आश्रित्य, यथा हलोऽनन्तरसंयोगः, हलोऽनन्तराः संयोगः इति सूत्रे ग्रामशब्दः अयं बह्वर्थः इति स्वरूपे, स्वरूपसूत्रे एकश्च शब्दः बह्वर्थः अक्षाः पादाः माषाः इति व्यवहारः अनुगम्यते, भाष्ये क्रियते। तत्र पश्यतु, तत्र शब्दानाम् एकत्वम् आश्रित्य हलोऽनन्तरसंयोगः इति सूत्रे उक्तमस्ति। ग्रामशब्दः अयम् एकः बह्वर्थः भवति। स्वरूपसूत्रे एकश्च शब्दः बह्वर्थः इति प्रयोगः। तर्हि तत्र शब्दैकत्वविषये हलोऽनन्तरसंयोगः इति सूत्रे शब्दैकत्वदर्शनम् आधारीकृत्य आचार्येण कथितमस्ति। स्वं रूपं शब्दस्य न स्वरूपाणाम् एकशेष एकविभक्तौ इति स्वरूपसूत्रे, स्वरूपसूत्रं नाम स्वरूपाणाम् एकशेष एकविभक्तौ इति सूत्रे भाष्ये तत्रापि एकत्वविषयम् अधिकृत्य दर्शनं प्रवृत्तमस्ति। तत्रापि शब्दैकत्वविषये आचार्यः प्रतिपादयति। तर्हि भिन्नम् इति एकं तत्र अस्ति। तदनन्तरं पुनः तत्र व्यवहारः अनुगम्यते इत्युक्ते भिन्नं दर्शनम् आश्रित्य, भिन्नं दर्शनम् आश्रित्य आश्रित्य व्यवहारः अनुगम्यते। नित्यानित्य एकानेक व्यवहारः अनुस्रियते, अनुगम्यते, भाष्ये क्रियते। शब्द एकत्वविषये, शब्द अनेकत्वविषये, शब्द नित्यानित्यविषये, शब्दस्य नित्यानित्यता विषये, शब्दस्य एकानेकव्यवहारविषये च महाभाष्ये तथा चिन्तनं प्रवृत्तमस्ति इति व्यवहारः अनुगम्यते इत्यर्थः। तदेव तत्र भाष्ये क्रियते। शब्दानां नानात्वम् आश्रित्य तत्रैव संयोगसंज्ञासूत्रे हलोऽनन्तरसंयोगः इति सूत्रे तद्यः सारण्यके, एतत् मया पूर्वं प्रतिपादितं, तद्यः सारण्यके ससमीपके सस्तण्डिलके वर्तते तस्य इदं ग्रहणम् इति भेदेन उपसंहारः क्रियते। अर्थात् संयोगसूत्रे भाष्ये आरम्भे शब्द एकत्वविषये प्रतिपादयति, तदनन्तरं पुनः अन्तिमसमये उपसंहारसन्दर्भे तत्र शब्दस्य भेदत्वमपि प्रतिपादयति। तर्हि तत्र उभयदापि प्रवृत्तिः अस्ति इति आशयः। शब्दस्य एकत्वविषये वेद महाभाष्ये पस्पशान्तिकेपि एवमस्ति, उभयदापि शब्दस्य प्रवृत्तिः इति तत्र उक्तं, परन्तु तदनन्तरं वदति प्रायेण शब्दः नित्यः इति पाणिनिना उक्तम् इति तत्र पतञ्जलि पस्पशाण्डिके तु वयं द्रष्टुं शक्नुमः। तर्हि तत्र यस्मिन् विषये एकः पक्षः वदति एकत्वं मुख्यम् इति वदन्ति चेत् तेषां कृते अन्यत् गौणमस्ति। तदेव तत्र पश्यतु, तत्र द्वयोः एकेषां यद् एकत्वं नानात्वं वा मुख्यं, तत्र अन्येषां विपर्ययः, अन्येषां गौणं भवति। यदा एकः पक्षः अस्ति तत्र ते शब्दस्य एकत्वम् अङ्गीकुर्वन्ति, तर्हि तेषां दृष्ट्या शब्दस्य नानात्वम् इति गौणं भवति। एकः पक्षः शब्दस्य नानात्वम् अङ्गीकुर्वन्ति, तर्हि तेषां पक्षे तद् मुख्यं भवति, एकत्वम् इति गौणः भवति। शब्दः नित्यः इति मुख्यः अस्ति चेत् शब्दः अनित्यः इति गौणः भवति। शब्दः अनित्यः इति स्वीकरोति तर्हि शब्दः नित्यः इति गौणः। एवं तत्र द्वयोः एकेषां यदि एकत्वं नानात्वं वा मुख्यं, तत्र अन्येषां विपर्ययः गौणमिति भावः। तत्र पश्यतु, एकत्ववादिनः शब्दनानात्वं, शब्दस्य नानात्वम् औपचारिकं शब्दैकत्वं च मुख्यं मन्यन्ते। नानात्ववादिनः च शब्दैकत्वम् औपचारिकं शब्दनानात्वं च मुख्यं मन्यन्ते इति विवेकः। एतत् सर्वं भवतां व्याख्याने दृश्यते, व्याख्याने अस्ति एतत् सर्वम्। एतद् तत्र पश्यतु, एकत्ववादिनः कथं किं चिन्तयन्ति? एकत्ववादिनां पक्षे एकत्ववादिनः शब्दनानात्वम् औपचारिकं शब्दैकत्वं च मुख्यत्वं मन्यन्ते। शब्दनानात्ववादिनः शब्दैकत्वम् औपचारिकं शब्दनानात्वं च मुख्यं मन्यन्ते इति विवेकः। तथा भवति एतेषां, तथा तेषां विवरणम् अस्ति इत्यर्थः। एकत्व तदेव तत्र यद् एकेषां मुख्यं तद् अन्येषां विपर्ययः इति कारिकायां। तत्र यद् मुख्यम् एकेषां तत्र अन्येषां विपर्ययः, तत्र अन्येषां गौणः सः, एकैकपक्षः भिन्नः। तर्हि यस्य पक्षस्य, यस्य एकत्ववादिनां पक्षे एकत्वं मुख्यं नानात्वं गौणं, नानात्ववादिनां पक्षे नानात्वं मुख्यम् एकत्वं गौणम् इति तेषां विपर्ययः भवति इति तत्र तदेव भिन्नं दर्शनम् आश्रित्य इति। वर्णं सत्यं, वर्णाः सत्यम् इति, पदवाक्यानि असत्यानि इति मीमांसा सिद्धान्ते ते अपि उक्तवन्तः। पदं सत्यम् अन्य सर्वम् असत्यम् इति भिन्नदर्शनप्रकारः। वाक्यमेव सत्यमस्ति अन्य सर्वं सत्यं नास्ति इति वैयाकरणानां मतं। वाक्यस्फोटमेव, अखण्डवाक्यस्फोटमेव परमप्रधानम् इति वैयाकरणानां मतं। वाक्यस्यैव शक्तिः अस्ति इति। तर्हि एतद् एकैक सिद्धान्तानुसारम् एवं परस्परभेदः भवति इत्याशयः तस्य। तावदेव तस्मिन् विषये वक्तव्यमस्ति। भिन्नं दर्शनमाश्रित्य व्यवहारः अनुगम्यते। तत्र यद् मुख्यम् एकेषां तत्र अन्येषां विपर्ययः इति आचार्यः तद् उपस्थापयति। तावदेव एतस्मिन् विषये। अत्यन्तसरलः श्लोकः, तत्र बहु विवरणं करणीयमिति किमपि नास्ति तत्र। तर्हि पठित्वा अग्रे गच्छामः। भिन्नं दर्शनमाश्रित्य, व्यवहारोऽनुगम्यते, व्यवहारोऽनुगम्यते। तत्र यन्मुख्यमेकेषां, तत्र यन्मुख्यमेकेषां तत्रान्येषां विपर्ययः, तत्रान्येषां विपर्ययः। इदानीं तर्हि इदानीं सः विषयः तत्र कारिकाद्वयं 370 470 च कारिके तत्र मीमांसा 370 वैयाकरणानां मतानुसारं तत्र प्रतिपादितं। तदनन्तरं पुनः 75, 76, 77 अग्रिमकारिकात्रयं 75, 76, 77 स्फोटे प्राकृतध्वनिभेदस्य प्रतीति तस्मिन् विषये प्रतिपादयति। स्फोटः स्फोटे प्राकृतध्वनिभेदः तस्य प्रतीति इति विषयः अस्ति। इदानीम् इतः परं तदेव अधिकतया ध्वनिविषयकमेव चलति। 78, 79, 80 ध्वनि स्फोटः, 70, 81, 82, 83, 84 इति ध्वनि अभिव्यक्ति मतभेदः तत्र एवमेवम् अग्रे गच्छति। अन्य सर्वम् इतः परं यत्किमपि अस्ति शताब् उपरि पर्यन्तं स्फोटविषयः एव तत्र चर्चाविषयः अस्ति। तर्हि स्फोटवादः इति एकया दृष्ट्या इतः आरम्भः भवति। तत्र नित्याशब्दार्थसम्बन्धाः इति वयं पठितवन्तः पूर्वं। नित्याशब्दार्थसम्बन्धाः तत्राम्नाता महर्षिभिः इति कारिकां स्मरतु। नित्याशब्दार्थसम्बन्धाः इति वयं पूर्वं पठितवन्तः। तस्यां कारिकाय तया कारिकया शब्दार्थसम्बन्धानां नित्यत्वं प्रतिज्ञातं। शब्दः नित्यः, अर्थः नित्यः, तयोः सम्बन्धः अपि नित्यः इति। शब्दार्थसम्बन्धानां नित्यत्वं तु प्रतिज्ञातं। तत्र कः शब्दः यस्य नित्यत्वम् उच्यते इति शिष्यजिज्ञासा शान्तये शब्दद्वैविध्यं ततः अर्थबोधप्रकारस्य उक्तः। साम्प्रतं नित्यत्वेन अभिमतस्य स्फोटरूपस्य शब्दस्य सति कालकृतपरिच्छेदे नित्यत्वं न स्यात् इति धृतादिवृत्तिभेदस्य प्रयोजकमाह। तत्र पूर्वमस्माभिः प्रतिज्ञातं शब्दः नित्यः, अर्थः नित्यः, तयोः सम्बन्धः अपि नित्यः। तत्र कः शब्दः? तत्रापि एतद् अस्माकं शब्दद्वैविध्यम् उक्तं पूर्वं। शब्दः स्फोटः शब्दः इति, अनन्तरं वैखरी इति शब्दः इति एतत् सर्वं वयं पूर्वं चर्चा व्याकरणशास्त्रस्य अष्टपदार्थीरूपमपि अस्माभिः प्रतिपादितं। तत्र अबोद्धारपदार्थाये ये चापि प्रतिपादकाः इति तत्र अष्टपदार्थीरूपस्य व्याकरणशरीरस्य विवरणमपि अस्माभिः कृतमासीत् इति एकवारं स्मरन्तु। तर्हि अत्र इदानीं साम्प्रतं नित्यत्वेन अभिमतस्य नित्यरूपेण अस्माभिः कथितमस्ति प्रतिज्ञातमस्ति स्फोटरूपः तस्य शब्दस्य सति कालकृतपरिच्छेदे कालकृतपरिच्छेदः भवति। तत्र कालकृतपरिच्छेदः नाम ह्रस्व दीर्घ प्लुत इत्यादि भेदाः दृश्यन्ते, उदात्त अनुदात्त स्वरित इत्यादि स्वरितादि भेदाः दृश्यन्ते। तर्हि यत्र भेदाः भवन्ति तेषां कथं नित्यत्वं भवति? तेषां नित्यत्वस्य हानिः भवति वा? धृतादिवृत्तिभेदः भवति, द्रुत विलम्बित इत्यादि भवति। अनन्तरं तत्र ह्रस्वदीर्घप्लुतादिभेदाः भवन्ति, उदात्तानुदात्तस्वरितादिभेदाः भवन्ति। एतेन कालकृतपरिच्छेदेन वा अन्यभेदेन नित्यत्वं न स्यात् इति चिन्ता न करणीया। नित्यत्वस्य कापि हानिः नास्ति। यत्किमपि तद् दृश्यते तत्सर्वं वस्तुतः स्फोटस्य नास्ति, तत्सर्वं ध्वनेः अस्ति। ध्वनौ यः भेदः भवति तद् वस्तुतः स्फोटस्य भेदः इव आरोपितः भवति, आरोपितभेदः भवति सः इति पुनः वक्तुम् आचार्यः अत्र आरम्भं करोति। अग्रिमकारिका इदानीं कारिकात्रयम् एतस्मिन् विषये अग्रे प्रतिपादयिष्यति। कारिकां पश्यामः। स्फोटस्याभिन्नकालस्य ध्वनिकालानुपातिनः ग्रहणोपाधिभेदेन वृत्तिभेदं प्रचक्षते। स्फोटस्याभिन्नकालस्य स्फोटस्याभिन्नकालस्य ध्वनिकालानुपातिनः ध्वनिकालानुपातिनः ग्रहणोपाधिभेदेन ग्रहणोपाधिभेदेन वृत्तिभेदं प्रचक्षते वृत्तिभेदं प्रचक्षते। तर्हि स्फोटे कालकृतभेदः नास्ति। भेदः इति यत्किमपि दृश्यते तत्तु केवलम् उपाधिकृतभेदः अस्ति इति वक्तुम् आरम्भः। स्फोटस्य अभिन्नकालस्य ध्वनिकालानुपातिनः ग्रहणोपाधिभेदेन वृत्तिभेदं प्रचक्षते इति कारिकायाः पदच्छेदः। स्फोटस्य अभिन्नकालस्य ध्वनिकालानुपातिनः ग्रहणोपाधिभेदेन वृत्तिभेदं प्रचक्षते इति पदच्छेदः। कारिकायाः अन्वयक्रमं पश्यामः। न भिन्नः अभिन्नः, न भिन्नः कालः अभिन्नकालः, अभिन्नकालस्य भिन्नकालरहितस्य कालभेदरहितस्य इत्यर्थः। अभिन्नकालस्य इत्युक्ते कालभेदः न भिन्नः कालः कालभेदः यस्य तस्य अभिन्नकालस्य अर्थात् यस्य कालभेदः नास्ति तस्य इत्यर्थः। अभिन्नकालस्य इत्युक्ते अभिन्नकालस्य अर्थात् एतस्य कालभेदः तु नास्ति एव, परन्तु किन्तु किन्तु इति अस्माभिः योजनीयं भवति। अभिन्नकालस्य किन्तु ध्वनिकालानुपातिनः, ध्वनिकालानुपातिनः इति अर्थात् यस्य स्फोटस्य व्यञ्जकरूपेण यः ध्वनिः भवति तस्य व्यञ्जकध्वनेः कालभेदः अस्ति, व्यञ्जकध्वनेः कालभेदः अस्ति। तत्र ह्रस्वदीर्घप्लुतभेदः भवति, उदात्त अनुदात्तस्वरितभेदः भवति। एतत् सर्वं कस्य भवति? व्यञ्जकध्वनेः भवति, न तु स्फोटस्य। तत्र कालभेदः अस्ति, कारणं वयम् उच्चारणं कुर्मः तर्हि ह्रस्व दीर्घ प्लुत द्रुत विलम्बित उदात्त अनुदात्त स्वरित इत्यादि बहवः भेदाः सन्ति। तर्हि सः भेदः वस्तुतः ध्वनेः भेदः, न तु स्फोटस्य। कारण स्फोटः अभिन्नकालः, तस्य कालभेदः नास्ति। परन्तु किं भवति? व्यञ्जकध्वनेः कालभेदम् आशृणोति, आश्रीयते स्फोटध्वनिः, स्फोटः। तदेव तत्र उच्यते ध्वनिकालानुपाती अस्ति सः, ध्वनिकालानुपाती अस्ति। ध्वनिकालानुपाती इत्युक्ते ध्वनिकालानुपाती तस्य ध्वनिकालम् अनुपतति, ध्वनिकालं तत्र अनुपतति इत्याशयः। अर्थात् कालिकयोगः नास्ति तस्य, तथापि ध्वनिकालं, ध्वनेः यः कालः भवति सः कालः कुत्र अनुपतति? स्फोटे अनुपतति। स्फोटे अनुपतति इति कृत्वा किं भवति? ध्वनिकालानुपाती भवति सः। तस्मादेव ध्वनिकालानुपाती इति शब्दः। ध्वनिकालम् अनुपतति, ध्वनेः कालं कुत्र अनुपतति? स्फोटे अनुपतति। अर्थात् प्रभावः भवति तस्य, प्रभावितः भवति एकया दृष्ट्या, तथा दृश्यते। तत् वयं पूर्वमपि उक्तवन्तः, यथा स्फटिकमणिरिव। यथा स्फटिकमणि इत्युक्ते स्वच्छम् अस्ति, तस्य कोऽपि वर्णः नास्ति, परन्तु तत्र कदाचित् अपरभिन्नवर्णस्य जपाकुसुमस्य वर्णः तत्र अनुपतति चेत् सः स्फटिकः रक्तवर्णः इव भासते। वस्तुतः सः रक्तवर्णः स्फटिकस्य नास्ति, सः रक्तवर्णः अनुपतति, अनुपतितः जपाकुसुमस्य वर्णः सः, परन्तु सः स्फटिकमणौ सः वर्णः अनुपतति। अनुपतति इति कृत्वा वर्णः स्फटिकः इव दृश्यते, रक्तवर्णः स्फटिकः इव दृश्यते। तर्हि रक्तवर्णत्वं स्फटिकस्य नास्ति। एवं स्फोटस्यापि कालभेदः नास्ति, परन्तु ध्वनेः यः कालः भवति सः कालः अनुपतति कस्य उपरि? स्फोटस्य उपरि। तेन कारणेन स्फोटः एकया दृष्ट्या ध्वनिकालानुपाती अस्ति, ध्वनिकालानुपाती अस्ति। तेन किन्तु ध्वनिकालानुपातिनः तत्र किं भवति? स्फोटस्य ग्रहणोपाधिभेदेन स्फोटस्य किं भवति? ध्वनिकालानुपातिनः स्फोटस्य, स्फोटस्य इत्यस्य विशेषणमस्ति एतद्वयं। स्फोटस्य विशेषणमस्ति किं किम्? अभिन्नकालस्य स्फोटस्य, ध्वनिकालानुपातिनः स्फोटस्य इति शब्दद्वयं स्फोटस्य विशेषणशब्दौ। किं किम्? अभिन्नकालस्य ध्वनिकालानुपातिनः स्फोटस्य इति अस्ति। स्फोटस्य किं भवति? ग्रहणोपाधिभेदेन ग्रहणं, तस्य ग्रहणं भवति, गृह्यते अनेन इति ग्रहणं, गृह्यते अनेन इति ग्रहणं। ग्रहणं नाम बुद्धि अथवा ग्रहण उपाधि नाम व्यञ्जकीभूतः ध्वनिः, स्फोटस्य व्यञ्जकीभूतः ध्वनिः तदेव ग्रहण उपाधि। स्फोटग्रहणं, स्फोटग्रहणस्य उपाधि किं भवति? स्फोटग्रहणस्य उपाधि नाम ध्वनिः, स्फोटग्रहणस्य उपाधि नाम ध्वनिः। स्फोटग्रहणं कथं भवति? ध्वनिना भवति, ध्वनिना भवति। तेन कारणेन स्पष्टं किं? ग्रहणोपाधिभेदः, ग्रहणस्य ग्रहणोपाधि नाम ध्वनि। कस्य ग्रहणोपाधि? स्फोटस्य। कीदृशस्य स्फोटस्य? ध्वनिकालानुपातिनः अभिन्नकालस्य, अभिन्नकालस्य ध्वनिकालानुपातिनः स्फोटस्य ग्रहणोपाधिभेदेन किं भवति? अर्थात् शब्दस्य ग्रहणोपाधि ध्वनि, तस्य ध्वनेः यः भेदः भवति तन्निमित्तीकृत्य, तं भेदं निमित्तीकृत्य किं भवति? वृत्तिभेदम् अस्ति इति प्रचक्षते, वृत्तिभेदम् अस्ति इति प्रचक्षते। प्रचक्षते इत्युक्ते एवं कथयन्ति। ग्रहण वृत्तिभेदं, वृत्ति इत्युक्ते भिन्न भिन्न वृत्ति, ह्रस्ववृत्ति, दीर्घवृत्ति, प्लुतवृत्ति, द्रुतावृत्ति, मध्यमा, विलम्बिता, एवमेवं वृत्तयः। ध्वनेः एते सर्वे वृत्तयः, ह्रस्व, दीर्घ, प्लुत, तद्विहाय पुनः किमस्ति? ह्रस्व दीर्घ प्लुत इति एकं भवति। तद्विहाय द्रुत, मध्यमा, विलम्बित। केचन द्रुतकालेन वदन्ति, वेगेन वेगेन वदन्ति। केचन मध्यमकालेन वदन्ति, मन्दं मन्दं वदन्ति। केचन विलम्बितं वदन्ति। विलम्बितं नाम बहु बहु अत्यन्तं मन्दम्, अत्यन्तं मन्दं, बहु बहु कालं स्वीकृत्य वदन्ति विलम्बितम् इति। पाणिनीयशिक्षायाम् एतस्मिन् विषये विवरणमस्ति। उच्चारणविषये द्रुत उच्चारणं, मध्यम उच्चारणं, विलम्बित उच्चारणम् इत्यादि विषये तत्र पाठक, उत्तमपाठकः कः, पाठकोत्तमः कः, पाठकाथमः कः इत्यादि विषये तत्र पाणिनीयशिक्षायां विवरणमस्ति। तत्र द्रुत, मध्यम, विलम्ब इत्यादि सर्व उच्चारणप्रकाराणां विषये तत्र विवरणमस्ति। एते सर्वे शब्दाः शिक्षाग्रन्थेभ्यः आगताः शब्दाः। ह्रस्व, दीर्घ, प्लुत, द्रुत, मध्यम, विलम्बित सर्वे विषयाः वस्तुतः उच्चारणसम्बन्धी विषयाः। एते वृत्तिभेदः। तर्हि स्फोटस्य वस्तुतः सः अभिन्नकालः, परन्तु ध्वनिकालानुपाति कारणं व्यञ्जकध्वनेः कालभेदः तत्र अनुपतति इति कृत्वा तत्र ध्वनिकालानुपाति अस्ति सः स्फोटः। तस्य ग्रहणोपाधिभेदेन तस्य ग्रहणाय शब्दम् अभिव्यञ्जयितुं गृह्णातुं ग्रहणाय यः उपाधिः भवति सः ध्वनिः उपाधिः ध्वनिः तस्मिन् वर्तमानभेदः तन्निमित्तीकृत्य वृत्तिभेदं, कुत्र वृत्तिभेदं, स्फोटस्य वृत्तिभेदम् अस्ति इति प्रचक्षते। वस्तुतः सत्यं नास्ति, परन्तु स्फोटस्य वृत्तिभेदम् अस्ति इति प्रचक्षते इति दृश्यते। किमर्थं? तद् वस्तुतः तस्य नास्ति अस्ति इति शब्दस्य प्रयोगः किमर्थम्? इति शब्दस्य प्रयोगः अत्र अस्ति इति अस्माभिः योजनीयं भवति। अस्ति इति प्रचक्षते, वस्तुतः नास्ति, वस्तुतः नास्ति, अस्ति इति तथा दृश्यते इति उच्यते। स्फोटः नित्यं, तेनैव कालकृतभेदानाम् अतीतः अस्ति स्फोटः, परन्तु स्फोटप्रकाशकस्य ध्वनेः ह्रस्वादिभेदाः द्रुतादिभेदाः अपि सन्ति। ध्वनेः यः वर्णः भवति, ध्वनेः यः वर्णाः भवन्ति ते सर्वे स्वीकृत्य, तान् स्वीकृत्य स्फोटः भासते इति कारणेन ध्वनिकृतभेदाः स्फोटस्य इति भ्रमः भवति। ध्वनिकृतभेदाः स्फोटस्य भेदाः इति भ्रमः भवति, वस्तुतस्तु तथा नास्ति। यदा तपरस्तत्कालस्य इति सूत्रं, तपरस्तत्कालस्य इति सूत्रे एकं वाक्यमस्ति, यथा भेर्याहन्ता भेरीम् आहत्य कश्चित् 20 पदानि गच्छति, कश्चित् 30, कश्चित् 40, स्फोटः तावानेव इति तत्र कश्चन विवरणं तत्र यथा भेर्याहन्ता भेरीमाहत्य, भवतां पुस्तके अस्ति विवरणे। भेरीमाहत्य कश्चित् 20 पदानि गच्छति, कश्चित् 30, कश्चित् 40, स्फोटः तावानेव ध्वनिकृता वृद्धिः इति तत्र एवमस्ति। अर्थात् नगाडे इति वदति खलु, तत्र तत् स्वीकृत्य यः आघातं करोति कश्चन, यदा आघातं करोति चेत् 20 दूरं 20 पदानि गच्छति, किञ्चित् अपरः करोति चेत् तत् 30 पर्यन्तं गच्छति, अनन्तरं किञ्चित् अपरः करोति चेत् 40 पर्यन्तं गच्छति। तत्सर्वं वस्तुतः तत्सर्वं वस्तुतः कस्य आधारेण गच्छति? ध्वनेः आधारेण गच्छति इत्यर्थः। स्फोटः तु एक एव अस्ति। अर्थात् एषः भेदः यदा 20 पदम् अथवा 30 पदम् अथवा 40 पदं ध्वनिः, तत्सर्वं वस्तुतः ध्वनेः कारणेन भवति, स्फोटस्य कारणेन न भवति। अर्थात् ध्वनेः द्रुतता स्फोटस्य नित्यतायाः बाधां न उत्पादयति इति आशयः। ध्वनेः द्रुतता वा विलम्बतता वा मध्यमा वा किमपि वा भवतु भेदः, कोऽपि वा भवतु भेदः, तद् वस्तुतः स्फोटस्य नित्यतायाः बाधां न जनयति इति कारिकायाः आशयः। किञ्चित् दीर्घं विवरणमस्ति एतस्य कारणम् एतत् इदानीं मुख्यविषयः आरब्धः खलु, ध्वनिः इति स्फोटः इति, तेन कारणेन अयं किञ्चित् तावदेव अस्ति एतस्मिन् विषये। भिन्नकालस्य किन्तु ध्वनिकालानुपातिनः स्फोटस्य ग्रहणोपाधिभेदेन वृत्तिभेदम् अस्ति इति प्रचक्षते, अस्ति इति प्रचक्षते इति तत्र कारिकायाः आशयः। अभिन्नकालस्य किन्तु ध्वनिकालानुपातिनः स्फोटस्य ग्रहणोपाधिभेदेन वृत्तिभेदम् अस्ति इति प्रचक्षते इति श्लोकस्य अन्वयः। पठामः। स्फोटस्याभिन्नकालस्य ध्वनिकालानुपातिनः ग्रहणोपाधिभेदेन वृत्तिभेदं प्रचक्षते अग्रिमश्लोकः। स्वभावभेदान्नित्यत्वे ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वने कालः शब्दस्येत्युपचर्यते स्वभावभेदान्नित्यत्वे ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वने कालः शब्दस्येत्युपचर्यते अस्तु। स्वभावभेदात् नित्यत्वे ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्य इति उपचर्यते इति तत्र पदच्छेदः। स्वभावभेदात् नित्यत्वे ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्य इति उपचर्यते। तत्र आचार्यः एकम् अवतारिकाम् उपस्थापयति। ननु एवं स्फोटे स्वतः कालकृतभेदाभावेऽपि, स्फोटे तु पूर्वमेव अस्माभिः उक्तं कालकृतभेदः तु नास्ति एव। कालकृतभेदाभावे अपि ध्वनिकृतकालभेदेन ध्वनौ कालभेदः अस्ति, तेन स्फोटेषु ह्रस्वदीर्घप्लुतेषु कालभेदमाश्रित्य, कुत्र स्फोटेषु ह्रस्वदीर्घप्लुतेषु ह्रस्ववर्णः दीर्घवर्णः प्लुतवर्णः इत्यादि कालभेदमाश्रित्य तपरसूत्रेण, तत्र तपरसूत्रे तपरस्तत्कालस्य इति सूत्रं कृतमस्ति है न। तत्र यदा तः परो यस्मात् तात्परश्च उच्चार्यमाणः वर्णः समकालस्यैव संज्ञा स्यात् इति तत्र उक्तमस्ति। अर्थात् तपरसूत्रेण अतत्कालयोः दीर्घप्लुतयोः यथा व्यावृत्तिः क्रियते तपरसूत्रे, यदा तपरसूत्रे किं क्रियते, अतत्कालयोः, अतत्कालयोः इत्युक्ते यस्य तपरकरणम् अस्ति येन सह तस्मात् तद्विहाय अन्यस्य व्यावृत्तिः भवति। यदा अत् इति उच्यते, ह्रस्व अकारः अत् इति उच्यते, तर्हि अत् इति तपरकरणेन कस्य कस्य व्यावृत्तिः भवति? तत्र दीर्घस्यापि व्यावृत्तिः भवति, प्लुतस्यापि व्यावृत्तिः भवति, रैट्। यदा वयम् अत् इति कुर्मः, अदेङ्गुणः, अदेङ्गुणः इत्यत्र अत् इति उक्तम्। अत् इति उक्तं ह्रस्व अकारः गुणः स्यात्, दीर्घाकारस्य व्यावृत्तिः, प्लुत अकारस्यापि व्यावृत्तिः। अथवा वयं वृद्धिः आदैच् इति आत् इति तपरकरणं कृतवन्तः, तेन दीर्घं वयं दीर्घस्य ग्रहणं कुर्मः, ह्रस्वस्य वा प्लुतस्य वा व्यावृत्तिः भवति। एवं यदा व्यावृत्तिः क्रियते तर्हि तथा द्रुतादिवृत्तीनां भेदेऽपि कालभेदमाश्रित्य अतत्काल व्यावृत्तिः स्यात् इति, तथा च द्रुतायां तपरकरणे मध्यमविलम्बितयोः उपसङ्ख्यानं कालभेदात् इति वार्तिकम् आरब्धव्यम् इति। द्रुतं मध्यम विलम्ब इत्यादि विषये तथा तु किमपि नियमः नास्ति, तदपि करणीयं भवति, तस्यापि वार्तिकं करणीयं भवति इति एकं पूर्वपक्षम् उपस्थापयति। यदा वयं तपरकरणं कृतवन्तः सूत्रे इतरकालव्यावृत्तिनिमित्तं, तद्वत् द्रुत मध्यम विलम्बित इत्यादि उच्चारणकालस्य कृतेपि वार्तिकस्य आरम्भः करणीयः यदा यदा तपरत्थकालस्य इति सूत्रवत् इति तत्र एकं मतम् उपस्थापयति, पूर्वपक्षम् उपस्थापयति। अनन्तरं तस्य आवश्यकता नास्ति इति आचार्यः अत्र प्रतिपादयति। यदा तपरसत्कालस्यैव, तपरसत्कालस्य इत्यत्र ह्रस्वदीर्घप्लुत इति अस्ति, द्रुतमध्यमविलम्ब इत्यादीनां कृते विशेषतया तत्र वार्तिकं करणीयम् इति वार्तिकम् आरब्धव्यं स्यात् इत्यतः। तदेव द्रुतायां तपरकरणे मध्यमविलम्बितयोः उपसङ्ख्यानं कालभेदात्। तत्र यदा द्रुतवर्णेन सह द्रुते तपरकरणं क्रियते तर्हि मध्यमविलम्बितयोः उपसङ्ख्यानं भवति इति, तदा तादृशं वार्तिकं किमपि करणीयं भवति इति आचार्यस्य मतम्। तर्हि तस्मिन् विषये तावदेव अवतारिकारूपेण उपस्थाप्य कारिकां पश्यामः। स्वभावभेदात् नित्यत्वे ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्य इति उपचर्यते इति उक्तम्। शब्दस्य नित्यत्वे, शब्दस्य इति अस्माभिः अध्याहारः करणीयः। शब्दस्य इति कंसे, शब्दस्य नित्यत्वे, शब्दः नित्यः इति सिद्धान्तपक्षम् आश्रित्य इत्यर्थः। शब्दस्य नित्यत्वे प्राकृतध्वनिरूपरूषितस्यैव शब्दस्य भानम् इति, तद् वस्तुतः नास्ति तत्र। प्राकृतध्वनिरूपरूषितस्यैव शब्दस्य भानम् इति अन्वये योजनीयम्। अर्थात् शब्दस्य इति ब्राकेट्, तदनन्तरं नित्यत्वे, शब्दस्य नित्यत्वे, एतदनन्तरम् एतत् ब्राकेट् मध्ये किं, प्राकृतध्वनिरूपरूषितस्यैव शब्दस्य भानम् इति। अर्थात् प्राकृतध्वनि, वैकृतध्वनि इति ध्वनिद्वयं, तत्र प्राकृतध्वनेः वर्णः, तत्र ह्रस्वः दीर्घः प्लुतः मध्यमा अथवा द्रुत मध्यमा विलम्बित इति सर्ववर्णाः विविध शेड्स्, भिन्नभिन्न शेड्स् भवन्ति। तर्हि एतैः वर्णैः कलर्स्, प्लुत कलर्स् भवन्तु, द्रुत मध्यम विलम्ब इत्यादि कलर्स् भवन्तु, एतैः वर्णैः युक्त एव स्फोटस्य भानं भवति, शब्दस्य भानं भवति। तस्य स्वभावः, तद्विहाय तु न भवति। तस्मादेव प्राकृतध्वनिरूपदूषितस्यैव शब्दस्य भानम् इति उच्यते। प्राकृतध्वनि, तस्य प्राकृतध्वनेः रूपरूषितम्, अर्थात् तस्मिन् ये ये रूपाणि, यानि रूपाणि भवन्ति, ह्रस्वदीर्घप्लुत द्रुतमध्यमविलम्बित इत्यादि यः कोऽपि वा भेदः भवति, तेन सहैव वस्तुतः शब्दः भासते। तद्विहाय शब्दस्य भासः न भवति, तेन सहैव शब्दस्य भासः इति स्वभावविशेषः। इति तस्य स्वभावविशेषः कस्य शब्दस्य नित्यमस्ति। नित्यत्वेऽपि स्वभावविशेषात्, नित्यत्वे अपि स्वभावविशेषात्। कीदृश स्वभावविशेषात्? प्राकृतध्वनिरूपरूषितस्यैव शब्दस्यैव दूषितस्य शब्दस्यैव भानम् इति स्वभावविशेषात्। तद् तस्य स्फोटस्य, नित्यस्य स्फोटस्य, नित्यस्य शब्दस्य स्वभावविशेषः। स्वभावः तादृशः अस्ति, तत्र किमपि कर्तुं न शक्नुमः। तदेव स्वभावविशेषात् ह्रस्वदीर्घप्लुताः किं भवति? ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वनेः कालः शब्दस्य इति उपचर्यते। कथं भवति स्वभाव? तर्हि पुनरेकवारं शब्दस्य ब्राकेट् नित्यत्वे, ततः आरम्भः श्लोकस्य, शब्दस्य नित्यत्वे अपि कथं भवति? प्राकृतध्वनिरूपरूषितस्यैव शब्दस्य भानम् इति स्वभावविशेषात्, तस्य स्वभावविशेषः एवमस्ति इति कृत्वा ह्रस्वदीर्घप्लुतादिषु वर्तमानः इति वयं योजयामः। पुनः ह्रस्वदीर्घप्लुतादिषु वर्तमानः कालः प्राकृतस्य ध्वनेः कालः, अर्थात् प्रकृति स्फोटस्य अन्तः यः प्रकृतिः भवति प्राकृतध्वनिः इति उच्यते। प्राकृतध्वनिरूपरूषितस्यैव स्फोटस्य भानात् स्फोटप्राकृतध्वन्योः निरक्षीरन्यायेन भिन्नत्वेन अप्रत्ययात् प्राकृतध्वनिः स्फोटस्य स्वभावः स्वरूपमिति स्वरूपभेदादिति तत्र विवरणे अस्ति। निरक्षीरभेदन्यायेन भवति, निरक्षीरन्यायेन भवति। नीरं क्षीरम् एतत् मिश्रणम् एकवारं भवति, तर्हि कः नीरः कः क्षीरः इति किं नीरं किं क्षीरम् इति अवगन्तुं वयं न शक्नुमः। यदि दुग्धे जलं स्थापयति चेत् दुग्धं किमस्ति जलं किमस्ति इति कथम् अवगन्तुं शक्नुमः? तद्वत् भवति अत्र। अत्र कालकृतभेदः तत्र आरोपितः भवति, एकवारं मिश्रणं भवति, तर्हि तत् कथं भवति? ह्रस्वदीर्घप्लुतादिषु वर्तमानः प्राकृतस्य ध्वनेः कालः शब्दस्य इति उपचर्यते। शब्दस्य इति आरोपयति, उपचर्यते इत्युक्ते आरोप्यते, उपचर्यते इत्युक्ते अध्यारोप्यते इति अर्थः। उपचर्यते नाम अध्यारोप्यते इति अर्थः, व्यवह्रियते इति यावत्। अर्थात् शब्दस्य स्फोटस्य नित्यत्वे अपि ह्रस्वदीर्घप्लुतादिषु वर्तमानः सः शब्दस्य नित्यत्वेऽपि उपचर्यते, सः भेदः उपचर्यते, उपचर्यते इति तथा व्यवह्रियते, आरोप्यते, अध्यारोप्यते इत्यर्थः। वस्तुतः तस्य नास्ति, तद् आरोपितमस्ति, वस्तुतः स्फोटस्य वा शब्दस्य वा भेदः नास्ति। सः भेदः कालकृतभेदः यदृश्यते तत्सर्वं वस्तुतः आरोपितभेदः इत्यर्थः, अन्यः भेदः नास्ति इत्याशयः। तावदेव वक्तव्यमस्ति। शब्दस्य नित्यत्वे प्राकृतध्वनिरूपरूषितस्यैव शब्दस्य भानम् इति स्वभावविशेषात् ह्रस्वदीर्घप्लुतादिषु वर्तमानः प्राकृतस्य ध्वनेः कालः, प्राकृतस्य ध्वनेः, प्राकृतध्वनिः अस्ति, वैकृतध्वनिः अस्ति, वैकृतध्वनिविषये अग्रे प्रतिपादयति। इदानीं प्राकृतध्वनिविषये वदति। प्राकृतस्य ध्वनेः यः कालः भवति सः कालः शब्दस्य इति उपचर्यते, शब्दस्य आरोप्यते, शब्दस्य अध्यारोपः क्रियते, वस्तुतः शब्दस्य नास्ति इति यावत् इति तस्य आशयः। पठामः। स्वभावभेदान्नित्यत्वे, स्वभावभेदान्नित्यत्वे ह्रस्वदीर्घप्लुतादिषु, ह्रस्वदीर्घप्लुतादिषु प्राकृतस्य ध्वने कालः, प्राकृतस्य ध्वने कालः शब्दस्येत्युपचर्यते, शब्दस्य इत्युपचर्यते।